त्रयोदश सर्ग मारुति निर्वेदः विमानातु संक्रम्य प्राकारं हरियूतपः हनुमान् वेगवानासीत् यथा विद्युद्घनान्तरे सम्परिक्रम्य हनुमान् रावणस्य निवेशनात् अदृष्ट्वा जानकीं सीतामब्रवीद् वचनं कपिः भूयिष्ठं लोलितालङ्का रामस्य चरता प्रियं न हि पश्यामि वैदेहीं सीतां सर्वाङ्गशोभनां पल्वलानि तटाकानि सरांसि सरितस्तथा नद्योऽनु पवनान्ताश्च दुर्गाश्च धरणीधराः लोलिता वसदा सर्वान् तो पश्यामि जानकीम् इह सम्पातिना सीता रावणस्य निवेशने आख्याता गृध्रराजेन न च पश्यामि तामहम् किं नो सीता तवैदेही मैथिली जनकात्मजा उपतिष्ठेत विवशा रावणं दुष्टाचारिणं क्षिप्रमुत्पततो मन्ये सीतामादाय रक्षसः बिभ्यतो रामबाणान्नामन्तरा पतिता भवेत् अथवा ह्रियमाणायाः पथि सिद्ध निषेविते मन्ये पतितमार्यायां हृदयं प्रेक्ष्य सागरं रावणस्योरुवेगेन भुजाभ्यां पीडितेन च तया मन्ये विशालाक्ष्या त्यक्तं जीवितमार्यया उपर्युपरि वा नूनं सागरं क्रमदस्तदा विवेष्टमाना पतिता समुद्रे जनकात्मजा अहो क्षुद्रेण चानेन रक्षन्ति शीलमात्मनः अपुन्दुर्भक्षिता सीता रावणेन तपस्विनी अथवा राक्षसेन्द्रस्य पत्नीभिरसितेक्षणा अदुष्टादुष्टभावाभिर्भक्षिता सा भविष्यति सम्पूर्णचन्द्रप्रतिमं पद्मपत्रनिवेक्षणं रामस्य ध्यायति वक्त्रं पञ्चत्वं कृपणागता हा राम लक्ष्मणेत्येवम् अयोध्ये चेति मैथिली विलप्य बहुवैदेही न्यस्तदेहा भविष्यति अथवा निहिता मन्ये रावणस्य निवेशने नूनं दालप्यते सीता पञ्जरस्तेव शारिका जनकस्य सुता सीता रामपत्नी सुमध्यमा कथमुत्पलपत्राक्षी रावणस्य वशं व्रजेत् विनष्टा वा प्रणष्टा वा मृता वा जनकात्मजा रामस्य प्रियभार्यस्य न निवेदयितुं क्षमम् निवेद्यमाने दोषः स्याद्दोषः स्यादनिवेदने कथं नु खलु कर्तव्यं विषमं प्रतिभाति मे अस्मिन्नेवं गते कार्ये प्राप्तकालं क्षमं च किं भवेदिति मतं भूयो हनुमान् द्रव्यचारयन् यदि सीतामदृष्ट्वाहं वानरेन्द्रपुरीमितः गमिष्यामि ततः को मे पुरुषार्थो भविष्यति न मेदं लङ्घनं व्यर्थं सागरस्य भविष्यति प्रवेशश्चैव लङ्काया राक्षसानां च दर्शनं किं मां वक्ष्यति सुग्रीवो हरयो वा समागताः किष्किन्धां समनुप्राप्तौ तौ वा दशरथात्मजौ गत्वा तु यदि काकुत्स्थं वक्ष्यामि परमप्रियं न दृष्टेति मया सीता तदस्यक्ष्यति जीवितम् परुषं दारुणं क्रूरं तीक्ष्णम् इन्द्रियतापनं सीतानिमित्तं दुर्वाक्यं श्रुत्वा स न भविष्यति तं तु कृच्छ्रगतं दृष्ट्वा पञ्चत्वगतमानसं वृषानुरक्तो मेधावी न भविष्यति लक्ष्मणः विनष्टौ भ्रातरौ श्रुत्वा भरतोऽपि मरिष्यति भरतं च मृतं दृष्ट्वा शत्रुघ्नोऽपि भविष्यति पुत्रामृतान् समीक्षात न भविष्यन्ति मातरः कौसल्या च सुमित्रा च कैकेयी च न संशयः कृतज्ञा सत्यसन्धश्च सुग्रीवा प्लवगाधिपः रामं तथागतं दृष्ट्वा ततस्त्यक्ष्यति जीवितं दुर्मना व्यथितादीनां निरानन्दा तपस्विनी पीडिता भद्रशोकेन रुमात्यक्षति जीवितम् वालिजेन तु दुःखेन पीडिता शोकसर्षिता पञ्चत्वं च गते राज्ञी तारापि न भविष्यति माता पित्रोर्विनाशेन सुग्रीवव्यसनेन च कुमारोऽप्यङ्गदः कस्माद्धारयिष्यति जीवितम् भर्तृजेन तु शोकेन व्यभिभूतावनौकसः शिरांस्यभि
हनिष्यन्ति तलैर्मुष्टिभिरेव च सान्त्वेनानुप्रदानेन मानेन च यशस्विना लालिताः कविराजेन प्राणां त्यक्ष्यन्ति वानराः न वनेषु न शैलेषु न विरोधेषु वा पुनः क्रीडामनुभविष्यन्ति समेत्य कविकुञ्जराः सपुत्रधाराः सामात्या भद्रव्यसनपीडिताः शैलाग्रेभ्यः वदिष्यन्ति समेत्य विषमेषु च विषमुद्बन्धनं वापि प्रवेशं ज्वलनस्य वा उपवासमतो शस्त्रं प्रचरिष्यन्ति वानराः घोरमारोदनं मन्ये गते मयि भविष्यति इक्ष्वाकुकुलनाशश्च नाशश्चैव वनौकसाम् सोऽहं नैव गमिष्यामि किष्किन्धां नगरीमितः न हि शक्ष्याम्यहं द्रष्टुं सुग्रीवं मैथिलीमिना मय्या गच्छति चेहस्ते धर्मात्मानौ महारथौ आशयातो गरिष्येते वानराश्च मनस्विनः हस्तादानो मुखादानो यतो वृक्षमूलिकः वानप्रस्थो भविष्यामि च दृष्ट्वा जनकात्मजां सागरानु पजे देशे बहुमूलफलोदके चितां त्यक्त्वा प्रवेक्ष्यामि समिद्धम् अरणीसुतम् उपविष्टस्य वा सम्यक् लिङ्गिनं साधयिष्यतः शरीरं दक्षयिष्यन्ति वायसाः श्वापदानि च इदं हर्षिभिर्दृष्टं निर्जाणमिति मे मतिः सम्यगापः प्रवेक्ष्यामि न चेत् पश्यामि जानकीम् सुजातमूला सुभगा कीर्तिमाला यशस्विनी प्रभग्ना चिररात्राय मम सीतामपश्यतः तापसो वा भविष्यामि नियतो वृक्षमूलिकः यतः प्रतिगमिष्यामि ताम दृष्ट्वा सिचेक्षणम् यदि तः प्रतिगच्छामि सीतामनधिगम्यताम् अङ्गदः सह तैः सर्वे वानरैः न भविष्यति विनाशे बहवो दोषा जीवन् प्राप्नोति भद्रकम् तस्मात् प्राणान् धरिष्यामि ध्रुवो जीवति सङ्गमः एवं बहुविधं दुःखं मनसा धारयन् मुहुः नाद्यागच्छत्तदा पारं शोकस्य कविकुञ्जरः रावणं वा वदिष्यामि दशग्रीवं महाबलं रामपत्नी कृता येन प्रत्याचीर्णं भविष्यति अथ वैनं समुत्क्षिप्य उपर्युपरि सागरं रामायोपहरिष्यामि पशुं पशुपतेरिव यदि चिन्तां समापन्नः सीताम् अनधिगम्यताम् ध्यानशोकपरीतात्मा चिन्तयामास वानरः यावत् सीतां हि पश्यामि रामपत्नीं यशस्विनीं तावदेतां पुरीं लङ्कां विचिनोमि पुनः पुनः सम्पाति वचनाच्चापि रामं यद्ध्यानयाम्यहम् अपश्यन् राघवो भार्यां निर्दहेत सर्ववानरान् इहैव नियतारो वत्स्यामि नियतेन्द्रियः न मत्कृते विनश्येयुः सर्वे ते नरवानराः अशोकवनिका चेयं दृश्यते या महाद्रुमा इमामधिगमिष्यामि न हि यं विजिता मया वसून् रुद्रां सदादित्या निश्वनौ मरुतोऽपि नमस्कृत्वा गमिष्यामि रक्षसां शोकवर्धनः चित्वा तु राक्षसान् सर्वान् इक्ष्वाकुकुलनन्दिनीं सम्प्रदास्यामि रामाय यथा सिद्धिं तपस्विने समुहूर्तमिव ध्यात्वा चिन्तावग्रतीतेन्द्रियः उदतिष्ठन्महातेजा हनुमान् मारुतात्मजः नमोऽस्तु रामाय स लक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रयमानिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः इमामधिगमिष्यामि न हीयं द्विचिता मया दिशा सर्वा समालोक्य यशोकवनिकां प्रति स गत्वा मनसा पूर्वमशोकवनिकां शुभाम् उत्तरं चिन्तयामास वानरो मारुतात्मजः ध्रुवं तदक्षो बहुला भविष्यति वनाकुला अशोकवनिका चिन्त्या सर्वसंस्कार संस्कृता रक्षिणश्चात्र विहिता नूनं रक्षन्ति पादपान् भगवानपि सर्वात्मानातिक्षोभं प्रवाति वै संक्षिप्तोऽयं मयात्मा च रामार्थे रावणस्य च सिद्धिं ने संविधास्यन्ति देवाः षड्गणास्त्रिह ब्रह्मा स्वयंभूर्भगवान् देवाश्चैव दिशन्तु मे सिद्धिम् अग्निश्च वायुश्च
पुरुहूतश्च वज्रभृत् वरुणः पाशहस्तश्च सोमादित्यो तथैव च अश्विनौ च महात्मानौ मरुतः सर्व एव च सिद्धिं सर्वाणि भूतानि भूतानां चैव यः प्रभुः दास्यन्ति मम ये चान्ये यदृष्टाः पथिगोचराः तदुन्नतं पाण्डुरदन्तमव्रणं शुचिस्मितं पद्मपलाशलोचनं द्रक्ष्ये तदार्यमदनं कदान्वहं प्रसन्नताराधिपतुल्यदर्शनं क्षुद्रेण पापेन नृशंसकर्मणा सुदारुणालङ्कृतवेषधारिणा बलाभिभूता ह्यबला तपस्विनी कथं नु मे दृष्टिपते अद्य सा भवेत् इति श्रीमद् रामायणे सुन्दरकाण्डे त्रयोदशः सर्गः।